नारायणीयं दशकं नैन्टीन् मृदोऽस्तु नप्ता मृदुधर्मकर्मटः प्राचीनबर्हिर्युवतौ सदत्रुतौ प्रचेदसो नाम सुचेदसः अजीजनत्वत् अजीजनत्वेत्करुणाङ्गुराणिव पितुः सिसृक्षा निरतस्य शासनात् भवत्तपस्या निरतादशाभिते वयोनिधिं पश्चिममेत्यतत्तडे सरोवरं सन्त त्रिशूर्मनोहरम् तदा भवत्तीर्थम् इदं समागतो भवो भवत्सेवगदर्शनातृतः प्रकाशमासात्य पुरः प्रचेदसाम् उपादिशद्भक्तमस्तवस्तवम् स्तवं जबन्त तममीजलान्तरे भवन्तमासे विशुदायुधं समाह। भवत्सुगास्वात् रसादमिष्वियान् बभूव कालो ध्रुवन्नशीकृदा तपोभिरेषाम् अधिमात्रवर्तिभिः सयज्ञहिंसा निरतो विभावितः पितापितेषां गृहयादनारद प्रदर्शितात्मा भवतात्मदां ययौ कृपाफलेनैव पुरः प्रकाशमाकाः पदकेन्द्रवाहनः विराजिचक्रादि परायुधांशुपिः पुजापिरष्टाभिरुतञ्जिदत्युतिः प्रचेदसां दावत् अयाचदामपि त्वमेव कारुण्य भवद्विचिन्तापि शिवाय देहिनां भवत्त्वसौरुद्रनुदिश्चकामदा अवाभ्यगान्तां तनया महीरुहां दयारमत्वं दशलक्षवत्सरीं सुदोस्तु दक्षो ननु दक्षनाश्च माम् प्रयास्य देदी न्यकदो मुदैवदान् ददश्च दीभूदलरोदिनस्तरून्कृतादहन्तो कृतादहन्तो न वारिताः तृमैश्च दत्तां तनयामवाप्युदाम् त्वदुत्तकालं सुगिनोऽपि रेमिरे अवाभ्यदक्षं च सुदं कृता त्वराः प्रचेदसो नारद लप्तयादिया अवापुरानन्दपदं तदा वितः त्वमीशवादालय नादपाहि मां सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा